संसारसमुद्रतार नौकायिताभ्यां गुरुभक्तिकाभ्यां वैराग्यसाम्राज्यः पूजनाभ्यां नमो नमः श्रीगुरुपादुकाभ्याम् कवित्ववाराशिनिशागराभ्यां दौर्भाग्यदावां बुधमालिकाभ्यां दूरीकृतानं रविपातिकाभ्यां नमो नमः श्रीगुरुपादुकाभ्याम् तथाययो श्रीपतितां समीयो कदाचिदप्याशु धरीन्द्रवर्य मूकाश्च वाचस्पतितां हिताभ्यां नमो नमः श्रीगुरुपादुकाभ्याम् अलीकनीकाशपदा हृदाभ्यां नानाविमोहादिनिवारिकाभ्यां नमज्जनाभीष्टचिप्रदाभ्यां नमो नमः श्रीगुरुपादुकाभ्याम् वालिमौलिरजरत्नकान्ति सरिद्विराजशकन्यगाभ्यां नृपद्वदाभ्यां नतलोकपङ्क्तेः नमो नमः श्रीगुरुपादुकाभ्याम् आपान्धकारार्कपरं पराभ्यां तापात्रयाहीन्द्रखगेश्वराभ्यां व्याध्यात्रिसंशोषणवादवाभ्यां नमो नमः श्रीगुरुपादुकाभ्याम् समाधिषट्कप्रदवैभवाभ्यां समाधिदानव्रतदीक्षिताभ्यां प्रमादवाङ्घ्रे स्थिरभक्तिकाभ्यां नमो नमः श्रीगुरुपादुकाभ्याम् स्वार्चापराणामखिलेष्टताभ्यां स्वाहा सहायाक्षदुरन्तराभ्यां स्वाद्धा च भावा पदपूजनाभ्यां नमो नमः श्रीगुरुपादुकाभ्याम् अवादिसर्प प्रजगारुडाभ्यां विवेकवैराग्यनिधि प्रदाभ्यां बोधप्रदाभ्यां कृतमोक्षताभ्यां नमो नमः श्रीगुरुपादुकाभ्याम् अन्तसंसारसमुद्रतार नौकायिकाभ्यां गुरुभक्तिकाभ्यां वैराग्यसाम्राज्यः पूजनाभ्यां नमो नमः श्रीगुरुपादुकाभ्याम् कवित्ववाराशिनिशागराभ्यां दौर्भाग्यदावां बुधमालिकाभ्यां दूरीकृतानं रविपातिकाभ्यां नमो नमः श्रीगुरुपादुकाभ्याम् आययो श्रीपतितां समीयो कदाचिदप्याशु दरिद्रवर्य मूकाश्च वाचस्पतितां हिताभ्यां नमो नमः श्रीगुरुपादुकाभ्याम् नीकनीकाशपदा कृताभ्यां नानाविमोहादिनिवारिकाभ्यां नमज्जनाभीष्टचिप्रदाभ्यां नमो नमः श्रीगुरुपादुकाभ्याम् आलिमौलिरजरत्नकान्ति सरिद्विराजशकन्यकाभ्यां
कृपाद्वदाभ्यां नतलोकपन्तेः नमो नमः श्रीगुरुपादुकाभ्यां पापान्तकारार्कपराभ्यां तापत्रयाहीन्द्रकगेश्वराभ्यां ध्यायाग्निसंशोषणवानवाभ्यां नमो नमः श्रीगुरुपादुकाभ्यां शमानिषट्कप्रदवै भवाभ्यां समाधिदानव्रतदीक्षिताभ्यां ब्रह्माण्डमन्त्रे स्थिरभक्तिकाभ्यां नमो नमः श्रीगुरुपादुकाभ्यां स्वच्छपराणामखिलेष्टकाभ्यां स्वाहा सहायाक्षदुरधराभ्यां स्वान्ता च भावप्रदपूजनाभ्यां नमो नमः श्रीगुरुपादुकाभ्यां कामादिसर्पप्रजगारुणाभ्यां विवेकवैराग्यनिधिप्रदाभ्यां बोधप्रदाभ्यां धृतमोक्षताभ्यां नमो नमः श्रीगुरुपादुकाभ्यां अनन्तसंसारसमुद्रतार नौकायताभ्यां गुरुभक्तिताभ्यां वैराग्यसाम्राज्यः पूजनाभ्यां नमो नमः श्रीगुरुपादुकाभ्यां कपित्ववाराशिनिशाकराभ्यां दौर्भाग्यदावां बुधमालिकाभ्यां दूरीकृतानां प्रविपातिताभ्यां नमो नमः श्रीगुरुपादुकाभ्यां तथाययो श्रीपतितां समीयो कदाचिदप्याशु दरिद्रवर्य मूकाश्च वाचस्पतितां पिताभ्यां नमो नमः श्रीगुरुपादुकाभ्यां नीकनीकाशपदाहृताभ्यां नानाविमोहानिनिवारिकाभ्यां नमाञ्जनाभीष्टप्रदाभ्यां नमो नमः श्रीगुरुपादुकाभ्यां मालिमौलिहजरत्नकान्ति सरिद्विराजशकन्यकाभ्यां नृपान्वदाभ्यां नतलोकपन्तेः नमो नमः श्रीगुरुपादुकाभ्यां पराभ्यां तापत्रयाहीन्द्रखगेश्वराभ्यां दद्याद्रिसंशोषणवानवाभ्यां नमो नमः श्रीगुरुपादुकाभ्यां शमानिषट्कप्रदवैभवाभ्यां समाधिदानव्रतदीक्षिताभ्यां रमानवाङ्घ्रि स्थिरभक्तिकाभ्यां नमो नमः श्रीगुरुपादुकाभ्यां चापराणामखिलेष्टकाभ्यां स्वाहा सहायाक्षदुरधराभ्यां स्वान्ता च भावप्रदपूजनाभ्यां नमो नमः श्रीगुरुपादुकाभ्यां सर्पप्रजगारुणाभ्यां विवेकवैराग्यनिधिप्रदाभ्यां बोधप्रदाभ्यां धृतमोक्षताभ्यां नमो नमः श्रीगुरुपादुकाभ्यां नमो
నమో